अहोविलेगारूढशैलमध्ये कृपावशात्कल्पितसन्निधानम् लक्ष्म्या समालिङ्गितवामभागम् लक्ष्मीन्द्रसिंहम् शरणम् प्रपद्ये। सभायै नमः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य निर्देशेन प्रचाल्यमानायाम् संस्कृतज्ञ स्वातन्त्र्य वीरस्मृति व्याख्यानमालायां चतुर्थदिने वयं स्मः। दिने अस्मिन् अस्मान् अनुगृह्णातुम् एवं तेषां स्वीयवचनेन आनन्द अनुभवं प्रदातुं च समागताः अतिथयः डाक्टर् चक्रवर्ती रङ्गनाथन् महाभागाः, अस्माकम् आचार्याः, तेभ्यः स्वागतीकरणाय अस्माकं कलाशालापक्षतः सम्प्रार्थ्यन्ते अस्माकं गुरवः नीडामङ्गलं लक्ष्मीन्द्रसिंहन् महाभागाः। नमस्कारः। नमस्कार। सर नमस्कार। नमस्कार भो। नमस्कार। श्रूयते इदानीं? श्रूयते अस्माकं प्रार्थनाम् अङ्गीकृत्य व्याख्यानमालायाम् अस्याम् अस्मान् उद्बोधयितुं समागताः सन्ति रङ्गनाथन् सार् इति प्रसिद्धाः तिरुपति मध्ये विद्यमान ओरियण्टल् कालेज् मध्ये ते अध्ययनं प्राथमिक अध्ययनं कृतवन्तः। अनन्तरम् आचार्य इत्यादिकं विद्यापीठे कृतवन्तः। अनन्तरं ते के इ देवनाथन् महोदयानां स्वामिनां मार्गदर्शने अपि विद्यावारिधि उपाधिम् अपि प्राप्तवन्तः इति। अनन्तरं ते विशिष्य सम्प्रदायसेवां कुर्वन्तः सन्ति। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुपुच्छविषाणहीनः तृणन्न खादन्नपि जीवमानः तत् भागधेयं परमं पशूनाम् इति प्रसिद्धं पद्यं वर्तते। नाम तेषां साहित्य अध्यापनं श्रोतुं बहवः उत्सुकाः भवन्ति। विद्यापीठे तेषामेव पृथक् नाम फ्यान्स् इति उच्यते, रजनीकान्तस्य फ्यान् भवन्ति, तद्वत् तेषामपि विद्यापीठे साहित्यविभागस्य फ्यान्स् बहवः भवन्ति। तेषां सकाशे अध्ययनं कर्तुं मम भाग्यं न प्राप्तम् इति। अनन्तरं ते एव तत्प्रथमं मां तिरुपतिविद्यापीठे पठितुम् अवकाशं परिकल्पितवन्तः इति इदानीं वक्तुम् अहं प्रभवामि। कुतः इत्युक्ते चन्द्रग्रहणदिने 97 मध्ये चन्द्रग्रहणदिने तैः आह्वानं कृतं विद्यापीठे आगत्य अध्ययनं करोतु इति। तदानीं चन्द्रग्रहणम् अनन्तरदिने विद्यापीठे मां शिक्षाशास्त्रविभागे अध्ययनं कर्तुं मां प्रेरितवन्तः के डाक्टर् के हैमवतीसं महोदयानां गुरुवर्याणाम् आदेशानुसारं कृतवन्तः इति इदानीम् अहं स्मरामि। ते तावत् विद्यापीठे क्विस् मास्टर् इति नाम्ना प्रसिद्धाः भवन्ति। अनन्तरं तिरुपति देवस्थानस्य सर्वेष्वपि साम्प्रदायिककार्यक्रमेषु तेषां योगदानं यथा वक्तुं न शक्यते। तेषां विना सम्प्रदायस्य नाम तिरुपतौ सम्प्रदाय वर्धनं नास्ति इति वक्तुं नास्ति संशीतिः। एवं तादृश विद्वांसः वेदान्त नाम तेषाम् उपन्यासः तेलुगुभाषायां द्राविडभाषायां अन्ये च अन्यासु भाषासु अपि ते सम्यक्
उपन्यासं कुर्वन्ति संप्रदाय उपन्यासं कुर्वन्ति तेषां कृते अस्माकं कलाशाला पक्षतः केन्द्रीय विश्वविद्यालय पक्षतः स्वागतं व्याहरामि ते तावत् संप्रति राष्ट्रीय संस्कृत विद्यापीठे साहित्य विभागे अध्यक्षाः सन्ति अनन्तरं बहूनां तत्र विद्यमान कार्यक्रमाणां अथवा योजना मध्ये तेषां योगदानं बहु अस्ति इति उक्त्वा मम अवकाशं परिकल्पितवद्भ्यः धन्यवादान् समर्पयामि नमो नमः धन्यवादः आचार्याः सम्प्रार्थ्यन्ते भवतां सौकर्यानुगुणं सभामिमाम् आरम्भं कुर्वन्तु इति धन्योऽस्मि श्रीवेङ्कटाद्रिलयः कमलाकामुकपुमान् अभङ्गुरविभूतिर्नस्तरङ्गयितुमङ्गलम् सशङ्खचक्रलाञ्छनस्य दूर्ध्वपुण्ड्रमण्डितः सकण्ठलग्नसत्तुडस्य नर्घपद्ममालिकः सितान्तरीयसूत्रे यज्ञसूत्रशोभितः ममाविरस्तु मानसे गुरुः स वेङ्कटेश्वरः सर्वेभ्यः अपि नमांसि भूयांसि मम तावत् महदिदं भागधेयं भवति यत् अत्यन्तं प्रेम्णा आदरेण गौरवेण च मामपि भवतां कलाशाला पक्षतः ममापि एकम् अथवा वाचिकीं वरिवस्याम् एकां विधातुं भवन्तः सर्वेपि अवकाशं कल्पितवन्तः इति भवद्भिः सर्वेभ्योऽपि आदौ अहं मम कृतज्ञतां निवेदयामि एवं नमस्कारांश्च अहं तावत् विशेषरूपेण ददामि पूर्वम् अत्र सर्वे मम परिचिताः नीडामङ्गलं वर्याः किञ्चित् अधिकमेव उक्तवन्तः अस्माकं साहित्य शास्त्रस्य विषये तेषामपि महती प्रीतिरस्ति इति अनेन ज्ञायते वयमेव एवं वदामः अतिशयोक्ति अलङ्कारे वयमेव नान्ये इत्येवं रूपेण साहित्यकाः एव भवामः तादृशरूपेण ते महोदयाः अत्यन्तं प्रीत्या आदरेण च दासस्य विषये बहु उक्तवन्तः तत्सर्वं सत्यं वा असत्यं वा इत्यत्र भवन्तः एव प्रमाणम् अस्तु नाम अधुना अस्माकं विषयः कः इति चेत् स्वातन्त्र्यम् इति यदस्माभिः प्राप्तम् अर्थात् 1947 इत्युच्यते किल तदेव सर्वदापि वयं स्मरामः इण्डिपेण्डेन्स् डे इण्डिपेण्डेन्स् डे वयम् अधुनापि स्वतन्त्राः वा न वा इत्यत्र संशयः जागर्ति सम्प्रतिपि जागर्ति किन्तु एतावत् स्वातन्त्र्यसङ्ग्रामे सम्पूर्णं जीवनमेव त्रिणीकृत्य तस्मिन् सङ्ग्रामे भागं गृहीतवन्तः ते सर्वेपि धन्यधन्याः ते न भवन्ति चेत् तेषाम् एतादृशरूपेण आत्मार्पणम् आत्मसमर्पणमिति यदस्माभिः उच्यते विशेषरूपेण शरणागतिविषये तदेव स्वातन्त्र्यसङ्ग्रामे अस्माकं पूर्वजाः एवमेव आत्मार्पणं कृतवन्तः स्वकीयं जीवनमेव तदर्थमेव एते तावत् त्रिणीकृत्य तत्र भागं गृहीतवन्तः तादृशाः यदि तस्मिन् समये नाभविष्यन् तर्हि वयं कथमत्र सुखेन जीवितुं प्रभवामः एकवारं चिन्तनीयं भगवतः कृते भागवतस्य कृते आचार्यस्य कृते वयं प्रतिदिनमपि नमस्कारं दद्मः किन्तु तेषां कृतेपि नमस्कारः प्रदेयः यतोहि वीरपुरुषाः इत्युच्यन्ते किल वीरपुरुषः नाम कः एतावत् स्वातन्त्र्यसङ्ग्रामे सर्वमपि आहुतिं कृतवन्तः नाम स्वकीयम्
आत्मानं एव तत्र आकृतिं कृतवन्तः सच संग्राम सोपि कश्चन यज्ञः भवत् सोपि कश्चन यागः भवत् सोपि कश्चन मखः भवत् नास्ति संदेहः किमर्थमिति चेत् सर्वत्र उच्यते युद्धस्यापि तत्र विशेषरूपेण कश्चन यज्ञः इत्युच्यते तद्वत् तादृशे यज्ञे स्वातन्त्र्यरूपे यागे एते सर्वेपि तत्र स्वकीयं तत्र आत्मानमेव हव्यत्वेन तत्र दत्तवन्तः तत्र कोऽपि सन्देहः नास्ति तादृशाः एते तावत् महापुरुषाः भवन्तु अत एव उक्तम् अस्माकं मङ्गलं श्रीकान्तमहोदयेन दत्तमस्ति ये आन्ध्रीयाः ये च नाम वस्तुतः विशेषरूपेण अन्यैः जनैः प्रस्तूयते प्रशंस्यते आन्ध्रत्वम् आन्ध्रभाषा च नाल्पस्य तपसः फलमिति आन्ध्रीयः भवतु आन्ध्रभाषाभावः भवतु सुन्दरतेलुङ्गिनिल् पाट्टिसैत् इत्येवं रूपेण प्रशस्यते किल तादृशी सा भाषा भवति आन्ध्रभाषा मृदुमधुरभाषा भवति अतः आन्ध्रत्वम् आन्ध्रभाषा च नाम आन्ध्रु आन्ध्रीयः इति भवति किल आन्ध्रदेशे यः तावत् लब्धजन्म भवति स च महान् भवति स च भाग्यवान् भवति किल अतः आन्ध्रत्वम् आन्ध्रभाषा च यस्तावत् तेलुगुभाषायाम् आन्ध्रभाषायां निपुणः भवति अथवा अभ्यस्तः भवति सोपि महान् भवति सोपि भाग्यवान् भवति तत्र सन्देहः नास्ति सर्वाः अपि कीर्तनाः बह्व्यः आन्ध्रभाषायामेव अस्ति सन्ति अत एव उक्तम् सा च भाषा अत्यन्तं मृदुमधुरा भाषा भवति किन्तु अन्ये वदन्ति एतत् जाङ्गिरिभाषा इत्येवं रूपेण वदन्ति अस्तु न अस्माकं तावत् तत्र किमपि किमस्ति वैरुध्यं नास्ति अङ्गीकुर्मः किन्तु सा च भाषा कीदृशी भवति किमर्थमुच्यते नाम आन्ध्रीयाः सर्वेपि स्वातन्त्र्यसङ्ग्रामे बहु अर्थात् योगदानं कृतवन्तः आत्मार्पणं कृतवन्तः ते के भवन्ति बहवः सन्ति तेषाम् एवमेव संस्कृतज्ञाः भवन्ति वा न वा आन्ध्रीयाः इत्यत्रापि काचन विचिकित्सा परिवर्तते किमर्थमुच्यते इति चेत् निःसंशयम् अस्माभिः वक्तुं शक्यते ये ये आन्ध्रीयाः कवयः भवन्ति ते प्रायः 99% संस्कृते लब्धप्रतिष्ठाः भवन्ति तत्र न कोऽपि संशीति लेशः किमर्थं नाम भवन्तः पश्यन्तु आन्ध्रकविता या भवति आन्ध्रियाणां काव्यं यद्भवति आन्ध्रियाणां रचना या भवति आन्ध्रियाणां यत्किमपि भवतु तत्सर्वमपि संस्कृतमिश्रितमेव भवति अत एव आन्ध्रत्वम् आन्ध्रभाषा च इति कदाचित् उक्तं स्यात् यतोहि संस्कृतस्य विषये सर्वेपि आन्ध्रीयाः बहु आदरं ददति किमर्थं नाम यमेव किल भाषा देवभाषा भवति अतः अत्र आन्ध्रराज्ये सर्वत्रापि संस्कृतस्य महान् प्रचारः अस्ति किमर्थं नाम तेषां काव्येषु सर्वत्रापि संस्कृतभाषायाः तत्र मिश्रणमस्ति एवं मिश्रणमिति न वक्तव्यं भोः संस्कृतविना संस्कृतभाषां विना आन्ध्रकविता तेलुगुकविता
अस्माभिः लेखितुं न शक्यते इत्येव नन्नय्य तिक्कन यर्रन इत्यादयः सर्वेपि तादृशरूपेण काव्यानि लिखितवन्तः। तेषाम् एकैकं तत्र प्रकरणं पश्यन्तु, सर्वत्रापि संस्कृतस्यैव प्राधान्यं भवति। अतः वीरपुरुषाः आन्ध्रीयाः ये वीरपुरुषाः ते संस्कृतज्ञाः भवेयुः, भवेयुर्वा न वा इति चेत् अवश्यं भवेयुः इति न, अवश्यं सन्त्येव, तत्र तावत् सन्देहः नास्ति। के भवन्ति भोः वीरपुरुषाः? के भवन्ति वीरपुरुषाः नाम के? वीरो नाम कः वस्तुतः? वीरशब्दस्य कोऽर्थः भवति? सर्वे वदन्ति एतावत् सङ्ग्रामे भागं गृह्णन्ति ते सर्वेपि वीराः वा इति। किमर्थं न, यः तावत् दृढमनस्कस्सन् तत्र युद्धभूमौ गच्छति। तत्र युद्धभूमिः इति न, अत्र युद्धभूमिः न, किन्तु यत्र यत्र गान्धिमहोदयस्य प्रचारः आसीत् तत्र सर्वत्रापि सर्वे भागं दत्त। वस्तुतस्तु अस्मिन्नेव काले अस्माकं तावत् प्रान्तीयभावना प्रसृता अस्ति, पूर्वम् एवं नासीत्। वयं सर्वेपि भारतीयाः, वयं सर्वेपि तत्र हैन्दवाः, इयमस्माकं जन्मभूमिः, जन्मभूमेः उद्धरणम्। अस्माकं सर्वेषामपि आङ्ग्लेयपालनं तावत् न भवितव्यं, वयं तावत् तेषां किं भवति विशिष्टाद्वैतमतरीत्या उच्यते दासभावः, तत्र तस्मात् विमुक्तिः। सर्वैः अपि तस्मिन् समये प्रार्थिता आसीत्। अत एव साक्षात् जननी जन्मभूमिश्च स्वर्गादपि गरीयसि इत्युच्यते। अत एव जन्मभूमेः रक्षणं करणीयं, वयं सर्वेपि भारतीयाः इति सङ्कल्प्य समस्तादपि प्रदेशात् सः आन्ध्रीयो वा भवतु, तमिळ्नाडीयो वा भवतु, कर्णाटकीयः, केरळीयः, उत्तराः, ये केऽपि भवन्तु नाम, तत्र तादृशीं प्रान्तभावनां परित्यज्य विहाय त्यक्त्वा ते सर्वेपि एकदैव, एकः एव नायकः। यदि बहुनायकत्वे किं भवति इति वयं जानीमः, अनर्थाय कल्पते। एकनायकः भवेत्, एकः एव नायकः भवति, तस्य वचनं सर्वैः श्रोतव्यमस्ति। सः यं पन्थानमाश्रित्य गच्छति तमेव पन्थानं तत्र वस्तुतः सर्वैः अपि, स एव पन्थाः सर्वैः अपि अनुसरणीयः अस्ति। अतः स च भवति वस्तुतः आदौ गान्धिमहोदयः। यदि सः एवं रूपेण उद्यमं न करोति स्म तर्हि कथं वा अस्माकम् एतादृशरूपेण तत्र स्वातन्त्र्यम् अस्माभिः प्राप्तं स्यात्? तर्हि यत्किमपि भवतु नाम कश्चन समावेशः भवति, काचित् संयोजना भवति, सर्वत्रापि भागग्रहणं करणीयं, तदपि कथं भोः इति चेत् निःस्वार्थता। यद्यस्माभिः अत्र भागः गृह्यते तर्हि अस्माकं स्वकीयं फलं किमपि लभ्यते वा इति न विचिन्तनीयम्। सर्वमपि देशाय, सर्वमपि भारतस्य राष्ट्राय, तादृश्या भावनया सर्वैः अग्रे गतं, फलं च साधितम्। अत एव वयम् अधुना सुखिनः, सर्वेपि सन्तोषेण स्मः इति चेत् ते तत्र वीरपुरुषाः एव मुख्याः भवन्ति। आस्तां तावत् बहवः सन्ति। आदौ गान्धिमहोदयः, सः किं कृतवान्? महात्मेति समाख्यानं, यस्य इह विदितं भुवि, लोकोत्तरं च चारित्रं,
स वाचां विषयः अस्ति नः इति एकः कविः वदति। सः यः तावत् इह भुवि महात्मा इति ख्यातिं प्राप्तवान्, लोकोत्तरं च चारित्रं यस्य च विद्यते स एव नः वाचां विषयः अस्ति। नाम अस्माकं सर्वेषामपि सर्वत्रापि सर्वेषामपि तत्र जिह्वाग्रेषु महात्मा गान्धिः तस्यैव नाम तावत् नरीनृत्यते। अतः महितः यश्च लोकस्य महतः अमहतोऽपि च आकुमारं यशो यस्य स वाचां विषयोऽस्तिनः। कश्चित् कविः लिखति एतादृशरूपेण स एव अस्माकं सर्वे आबालगोपालमित्युच्यते। नाम वस्तुतस्तु आकुमारं वृद्ध तावत्पर्यन्तं स एव विषयो भवति। यः अभ्यस्यति कलावेकः धर्मसूनुरिवापरः आसिधारं व्रतं तीव्रं स वाचां विषयोऽस्तिनः। आसिधारा व्रतं यः आचरितवान् स एव अस्ति। भोः तत्र स्वातन्त्र्यसङ्ग्रामे केवलं ब्राह्मणाः भागम् अगृह्णन् वा, केवलं क्षत्रियाः वा, अथवा आहोस्वित् वैश्याः वा, अथवा शूद्राः वा, अथवा अन्ये, किम् एकः एव वर्णः तत्र भागं गृहीतवान् वा? नास्ति किल। सर्वे वर्णाः जगति यावन्तः वर्णाः विद्यन्ते ते सर्वेपि भागं गृहीतवन्तः। तत्र पक्षपातः नासीत्, जातिमतभेदः नासीत्। जातिमतभेदम् उल्लङ्घ्य नाम परित्यज्य सर्वेपि भागम् अगृह्णन्। तत्सर्वम् अस्माभिः तावत् वस्तुतः चिन्तनीयमस्ति। अयम् अस्मदीयः, अयं मदीयः, अयं मज्जातीयः, अयं मम कुलीन इत्यादिकं नास्ति। भारतस्य स्वतन्त्रतायै जगति विद्यमाना नाम अत्र विद्यमानाः सर्वेऽपि वर्णाः भागम् अगृह्णन् इति अस्माभिः चिन्तनीयमस्ति। एवञ्च योऽभ्यस्यति तत्र ब्रह्मक्षत्रे विशशूद्राः अन्त्यजाः स्वपचाः अपि इति काव्ये अस्ति। नाम ब्रह्म क्षत्रे विशः शूद्राः सुलभतया अवगम्यते, अन्त्यजाः स्वपचाः एतत् सर्वं सुस्पष्टम्। अपि आत्मैव अभून् मुनेर्यस्य स वाचां विषयोऽस्तिनः, महेश्वरे परं श्राद्धः परं सद्योगमास्थितः, योप अपाकरोद्भियं सर्वान्। यः तावत् भियं भीतिः या भवति अस्माकं किं स्वातन्त्र्यम् आगच्छति वा न वा इत्यत्र या भीतिः सर्वेषां मनस्सु आसीत् तां भीतिं सर्वामपि दूरीकृतवान् स च महात्मा गान्धी। अतः स वाचां विषयः अस्ति नः, यः न हृष्यति सम्पत्या विपत्या च न दुःख्यति शुभोदर्काः क्रियाः कुर्वन् स वाचां विषयोऽस्तिनः। पश्यन्तु भोः, यदा अस्माभिः शुभं कर्म आचराम जानीम किल श्रेयांसि बहुविघ्नान्, तस्मिन् समये कश्चन विषयः अर्थात् किं भवति अस्माभिः एतत् कार्यार्थं गन्तव्यमिति, तदानीं किमपि निमित्तं शुभनिमित्तं न भवेत्, तर्हि किं कुर्मः? अरे मास्तु इति त्यजामः। किन्तु प्रारब्धमुत्तमजनाः न परित्यजन्ति किल, प्रारब्धम् उत्तमजनाः न कदापि परित्यजन्ति। तादृशाः पूर्वतनाः अस्माकं पूर्वजाः गतशतके ये आसन्, स्वातन्त्र्यसङ्ग्रामसन्दर्भे ये आसन्, किं केवलं ते युद्धार्थं वा? तथा नास्ति। सर्वेपि बहवः पण्डिताः आसन्, बुद्धिमन्तः आसन्, धीमन्तः आसन्, मतिमन्तः आसन्। तेषां तत्र वाक्षु कीदृशं, तत्र कविता नाम कीदृशी कविता निःसृता भवति, तेषां भावना कथं भवति इत्यादिकं सर्वमपि आलोचनीयम्।
अतः यः न हृष्यति सम्पत्या सम्पत्तिः भवति चेत् सन्तोषः विपत्या च न दुःख्यति विपत् भवति चेत् दुःखम् अरे अस्माभिः अस्माभिः अस्माकम् एवं कष्टमागतम् इच्छादिकं विचिन्त्य तथैव निमग्नो भवतु तथा न करणे सम्पत् वा भवतु विपत् वा भवतु किन्तु अस्माकं भारतदेशस्य स्वतन्त्रता मुख्या भवति अस्माकं भारतदेश कः अस्माकं माता भवति भोः अतः मातुः तावत् दास्य विमुक्ति अस्माकं मातुः रक्षणं अस्माकं मातुः सेवनम् अस्माकं मातुः पादवन्दनम् एतदेव किल मुख्यम् अत एव तत्र शुभोदर्काः क्रियाः कुर्वन् स वाचां विषयः अस्ति नः शुभोदर्काः नाम सर्वदापि शुभपरिणामाः इत्येव स्तुतिनिन्दे अनादृत्य लोकसङ्ग्रहतत्परः इच्छति ब्रह्मभूयं यः स वाचां विषयोऽस्ति नः पश्यन्तु भोः वयं यत्किमपि कार्यं कुर्मः तस्मिन् समये केचन असूयाणवः भवन्ति ते किं कुर्वन्ति निन्दन्ति यदि निन्दावचनं शृणुमः तर्हि कार्यं न भवति किल अतः स्तुतिर्वा भवतु निन्दा वा भवतु एतत् सर्वम् अनादृत्य अरे भवन्तः एतादृशं कर्म कुर्वन्ति किम् अस्मिन् कर्मणि साफल्यं भवन्तः प्राप्तुं शक्नुवन्ति वा इति वदन्ति भोः डिस्करेज् इत्युच्यते किल तादृशरूपेण वदन् भोः समीचीनं किल अस्तु वयं गृहे एव तिष्ठामः वयं तत्र न गच्छामः यत्र यत्र गान्धिमहोदयस्य वा अन्यस्य तावत् प्रचारः भवति सन्देशः भवति तत्र सर्वे गच्छन् पश्यन्तु अस्माभिः सर्वैः अधुना तत्र बहूनि यन्त्राणि सन्ति तैः यन्त्रैः अस्माभिः बहु कार्यं सम्पाद्यते पूर्वं कथं भोः अधुना मेसेज् द्वारा सर्वमपि साधयितुं शक्यते तस्मिन् समये गूढचाराः आसन् तत्र तत्र किं भवति आङ्ग्लेयाः सर्वेपि ताडयन्ति स्म अथापि कोऽपि तस्य समीपं गत्वा अस्माकं तावत् समूहे अस्माकं प्रचारे अयं विषयः अस्ति इति उक्त्वा धनं सम्प्राप्य एतादृशं निन्दा जीवनं केनापि तस्मिन् समये न प्राप्तम् अत एव साफल्यमस्माभिः आसादितम् भवन्तः जानन्ति अतः स्तुतिनिन्दे अनादृत्य लोकसङ्ग्रहतत्परः येन नीतः अनुशिष्टश्च मर्त्यलोकोऽपि नाकति अरे यदा नेता कश्चित् भवति चेत् स किं कृतवान् मर्त्यलोकः यः भवति सोऽपि नाकति नाकति नाम नाक इव आचरत् अर्थात् नाकः स्वर्गः अयं मर्त्यलोकः अयं भूलोकः अस्मिन् अयमपि लोकः स्वर्गलोकतुल्यः आसीत् लब्धालोकः सः मोदः स वाचां विषयोऽस्थिनः यदा अस्माभिः स्वातन्त्र्यं प्राप्तं तस्मिन् समये यतो हि कालिदासः वदति क्लेशफलेन हि पुनर्नवतां विधत्ते इति क्लेशफलेन हि पुनः वस्तुतस्तु यः तावत् सम्यक् कार्यं कृत्वा तदनन्तरं फलं प्राप्नोति तस्य यावान् आनन्दः भवति तावान् सन्तोषः तावत् यः कार्यम् अकृत्वा फलं प्राप्नोति सः न तावन्तम् आनन्दं प्राप्नोति इदत् सत्यं पठित्वा परीक्षां विलिख्य साफल्यं प्राप्नुमश्चेत् आनन्दम् अधुना करोना कालः समाप्तः सर्वे तावत् किं कृतवन्तः आन्लैन् मध्ये परीक्षां लिखितवन्तः तर्हि कथं लिखन्ति बुक् दृष्ट्वैव लिखन्ति तदपि सम्यक् न लिखन्ति किं भोः अस्ति वा मोदः प्रमोदः आनन्दः नास्ति किल सम्यक् पठित्वा मासद्वयं मासत्रयं पठित्वा पठित्वा तदानीमेव विलिख्य यावदागच्छति
स्मृतिपथे यावान् विषयः आगच्छति झटिति विलिख्य घण्टात्रयं विलिख्य हा अद्य परीक्षा सुसम्पन्ना क्लेशस्य फलं मया प्राप्तमस्ति मया ये ये विषयाः पठिताः ते विषयाः प्रायः अत्र आगताः अहं तान् विषयान् एव लिखितवान् अनन्तरं कर्मण्येव अधिकारस्ते मा फलेषु कदाचित् अनन्तरं देवः प्रमा किल अतः क्लेशफलेन हि पुनर्नवतां विधत्ते तादृशरूपेण एते सर्वेपि तत्र भागं गृहीतवन्तः अतः लब्धा लोकः सहामोदः इत्येवं रूपेण वदन्ति एतादृशः तत्र विशेषरूपेण अस्माकं तावत् पूर्वजाः तत्र भागं गृहीतवन्तः एवमेव आन्ध्रीयाः मया उक्तं किल बहवः आन्ध्रीयाः नेक्स्ट् तत्र विशेषरूपेण अस्मिन् स्वातन्त्र्यसङ्ग्रामे भागं गृहीत्वा ते प्रायः कवयः अपि आसन् विशेषरूपेण फ्रीडम् फैटर् इत्युच्यते किल तत्र अल्लूरि सीतारामराजु इति एकः तस्य दर्शनेनैव अयं कीदृशः तं दृष्ट्वा तस्मिन् काले अन्येपि बिभ्यति स्म तादृशः भवति अल्लूरि सीतारामराजः इति एवं गुरजाड अप्पारावः अयमपि न केवलम् आन्ध्रकविः अपि तु संस्कृतकविः मया पूर्वमेव उक्तं प्रायः सर्वेपि आन्ध्रीयाः कवयः संस्कृतं जानन्ति संस्कृतपदानि उपयुज्यैव कविताः लिखन्ति लिखितवन्तश्च तत्र सन्देहः नास्ति यदि एकैकं पश्यामः तर्हि तत्रैव अस्माभिः ज्ञातुं शक्यते एवमेव आदौ के आन्ध्रीयाः आन्ध्रवीरपुरुषाः के सन्ति वस्तुतस्तु वीरपुरुषाः इति उच्यन्ते चेत् वीरशब्दस्य बहवः अर्थास्सन्ति वीरो नाम कः साहित्यकाः वदन्ति यत्र तावत् उत्साहः स्थायिभावः भवति नाम परपराक्रमादि स्मृतिजन्मा औन्नत्याख्यः यः उत्साहः सः वीरः इत्यस्ति जानन्ति परपराक्रमादिजन्मा नाम परस्य पराक्रमं दृष्ट्वा अस्माभिरपि एवमेव गन्तव्यमिति यस्य मनसि उत्साहः भवति उत्साहः स्थायिभावः भवति वीरः रसः भवति बहु सम्यक् साहित्यकाः वदन्ति को नाम वीरः उत्साहं विना किमपि कार्यं वयं कर्तुं न शक्नुमः किल जानन्ति भवन्तः अनुत्साहेन कार्यं न सिद्ध्यति उत्साहेनैव कार्यं सिद्ध्यति एवम् उक्त्वा तत्रापि किं वदति वीरः अपि चतुर्धा अस्ति दानवीरः दयावीरः युद्धवीरः धर्मवीरः इति तत्र चतुर्धा वीरस्य तावद् वैविध्यम् दानवीरः भवति कर्णः अर्थात् अयम् अस्य सविधे कियदधिकं मे इत्येवमुक्त्वा विप्रवेशेण इन्द्रः आगत्य कवचकुण्डलादिकम् अपृच्छत् तदानीं किं जातम् अयं वदति कर्णः भोः सभ्यानुद्दिश्य इदं कवचम् आरमणीयं भवति त्वक् अस्ति किल आरमणीयं भवति कुण्डलं यद्भवति तदपि सुवर्णत्वात् आरमणीयम् अस्ति यदि साक्षात् अयं मम प्राणान् पृच्छति चेत् मामेव पृच्छति चेत् अहं मदीयेन खड्गेनैव शिरः कर्तयित्वा रुधिरयुक्तं शिरः तस्य कृते अहं दातुं शक्नोमि किल इति वदति अयं कर्णः किन्तु अयं न पृष्टवान् कवचमिदम् अरमणीयं कुण्डलमेतद् अरमणीयमस्ति एतत् पृच्छति सम्यक् नास्ति यदि प्राणानेव
यदि पृष्टवान् स्यात् तर्हि अहं स्वयमेव शरकर्तनं कृत्वा तत्र असृग्युक्तं शिरः एव अहं दद्यां किल इति वद। एवं दयावीरः, दयावीरविषये एकम् उदाहरणमस्ति। शिबिचक्रवर्ति सः किं कृतवान्, एकः कपोतः शेनस्तावत् कपोतं कपोतमांसं स्वीकर्तुमिच्छत्। कपोतः शरणागतिमकरोत् शिबिचक्रवर्ति विषये। तदानीम् उक्तवान् शिबिचक्रवर्ति, न कपोत, भवन्तम् अन्वपि स्पृशतु शेन समुद्भवात् भयम्, भवदर्थं त्रिणीकृतमेतत् शरीरम्, आयुः भवतां भवतु इत्येवं रूपेण दयावीरः भवति सः शिबिचक्रवर्ति। यु डोंट् वरी, भवतां शरीरं न गच्छति, आयुः यद्भवति, आयुः कुशलम् एतत् कळेवरम् इति वदति दयावीरः। शेनमुद्दिश्य वदति, अरे शेन, भवान् कृपया तस्य शरीरं मा स्वीकरोतु, तदपेक्षया सुन्दरं मम शरीरमस्ति। कपोतस्य शरीरं कियद्भवति भोः, सुन्दरं शरीरं मम अस्ति, भवान् स्वीकरोतु, अहम् आगच्छामि। दयावीरः भवति। एवं युद्धवीरः, रावणमुद्दिश्य रामचन्द्रः वदति, अरे रावण, दीनान् दानवान् अथवा दीनान् देवान् भवान् विद्राप्य वहति, किमपि नास्ति भोः, मम बाणवेगं निरोद्धुं स्वीकर्तुं शिरसि धर्तुं वा महेश्वरोऽपि न प्रभवति इत्यवोचत् रामः। एवं दया युद्धवीर, धर्मवीरः कः इति चेत्, युधिष्ठिरः धर्मवीरः भवति। स तु वदति युधिष्ठिरः, मम कृते राज्यलक्ष्मीः मास्तु, मम शिरसि कृपाणाः पतन्तु, मां यमः नीत्वा गच्छतु, किन्तु मम मनः न मनागपैति धर्मात् इति वदति। धर्मत्यागं, धर्मच्युतिः, सत्यच्युतिः मया कर्तुं न शक्यते भोः। चत्वारः वीरः, एवं पाण्डित्यवीरः, एतादृश वीराः अस्माकं पूर्वजास्सर्वेपि सर्वत्रापि अन्तर्भवन्ति। एते तावत् दानवीराः भवन्ति, दयावीराः भवन्ति, युद्धवीराः भवन्ति, धर्मवीराः भवन्ति, पाण्डित्यवीराश्च भवन्ति। एते सर्वे पाण्डित्यवीरः कथं भवेत्, अरे यः कश्चिदागच्छतु नाम हयग्रीवप्रसादलब्धोऽहम् इति वदति, सात्विकाहङ्कारः। एवञ्च तादृशरूपेण अस्ति अत्र, आन्द्रियाः ये भवन्ति तेषु एते सर्वेपि तत्र मुख्याः भवन्ति। तत्र अस्माभिः उक्तं पूर्वमेव, अयमस्ति अल्लूरि सीतारामराजु गुरजाड अप्पार, सोऽपि महान् कविः भवति। एवं गुर्रं जाशुवा, सः मुस्लिम्जनः भवति, अथापि बहु सम्यक् तत्र स्वातन्त्र्यसङ्ग्रामे भागम् अगृह्णात्। एवं तत्र कविताः अपि अलिखत्। एवं दुग्गिरालगोपालकृष्णय्या इति एकः, एवं वासिरेड्डि वेङ्कटाद्रिनायुडु इति एकः, एन् जि रङ्गा इति एकः, एवम् अन्येपि तत्र बहवः सन्ति, अस्माभिः सङ्गृहीतमस्ति। एवं दुर्गाबाय् देश्मुख् इति एकः, वरदराजुलु नायुडु इति अपरः, an Indian journalist and Indian independence activist. He was also the founder of the Indian Express. Ityapyasti Durgabai Deshmukh, evam Uyyalavada Narasimharedi iti ekah, evam Kandukuri Veereshalingam, such a mahan bhavati bho, social reformer, writer, editor, performed first widow marriage ityadikam. Satu
संस्कृते विद्यमानान् कांश्चन ग्रंथान् तत्र अनूदितवान्। नाम रत्नावली इति एका नाटिका भवति, एवं किरातार्जुनीयस्य एवम् अन्येषां च एतादृशरूपेण सः अनुवादमपि कृतवान् भोः। स तु कन्दुकूरि वीरेशलिङ्गं पङ्क्तुलु इत्युच्यते, तादृशाः भवन्ति। एवं पिङ्गळि वेङ्कय्या इति एकः, एवम् अयमेव जानन्ति वा फ्रीडम् फैटर् भवति, इण्डियन् नेशनल् फ्लाग् डिसैनर् स एव भवति, या पताका अस्माभिः सर्वदा वन्द्यते, तस्याः पताकायाः अयमेव तत्र रूपकर्ता भवति इति अस्ति। एवं भोगराजु पट्टाभि सीतारामय्या इति फ्रीडम् फैटर्, अयमेव फौण्डर् आफ् आन्ध्रा बेङ्क्, एवमस्ति, जानन्ति भवन्तः। एवं पिडिमर्रि वेङ्कटसुब्बाराव्, अयमेव रैटर् आफ् द नेशनल् प्लड्ज् इण्डिया, रिटन् इन् तेलुगु फस्ट्, लेटर् ट्रान्स्लेटेड् टु अदर् देन् इण्डियन् लाङ्ग्वेजस् इत्यपि अस्ति। एवं टङ्गुटूरि प्रकाशविषयकः पन्तुलु, अयं तावत् आन्ध्रकेसरि इत्युच्यते, अस्य तावान् प्रभावः वयं सर्वमपि वक्तुं न शक्नुमः, केवलं स्थालीपुलाकन्यायेन मया उच्यते। एवम् आरुट्ल रामचन्द्रारेड्डि इति एकः, अयं तावत् इण्डियन् फ्रीडम् फैटर् भवति, तेलङ्गाणा मूमेण्ट् लीडर् फ्रम् नल्गोण्डा अयमस्ति। एवं पोतु नरसिंहारेड्डि, अयं सत्याग्रहः अस्ति किल गान्धीमहोदयेन सह अयं स्थितवान्, लीडर् अपि भवति, आदिलाबाद् यदि भवति ततः अयम् आगतवान् अस्ति। एवं वड्रे रामचन्द्रारेड्डि अयमस्ति, अयमपि सत्याग्रह मूमेण्ट् यद्भवति तत्र अयं बहु भागं गृहीतवान्। एवं पोट्टि श्रीरामुलु, रेस्पान्सिबल् फार् द फार्मेशन् आफ् लिङ्ग्विस्टिक् स्टेटस् इन् इण्डिया इति, डैड् आफ्टर् फास्टिङ्ग् फार् स्टेट् हुड् इत्येवं रूपेण। एवं वाविलाल गोपालकृष्णय्या, अयं तावत् गान्धियन्, गान्धीयवादे भवति, वादी भवति। एवं नैपाडि सुब्बाराव् पन्तुलु, अयमपि तत्र हिन्दू इति या पत्रिका भवति तस्यापि तस्मिन् गणे वयमस्ति। सरोजिनी नायडु, इयं कथं वा तस्मिन् समये कृतवती। एवं चौधरी सत्यनारायण, सोपि तथा आसीत्। एवम् अनभेरि प्रभाकर्राव्, एवं गौतु लच्छन्ना, एवं हनुमन्तु इति एकः, गोपराजु रामचन्द्राराव्, एवं त्रिपुरणे रामस्वामी चौधरी, एवं त्रिपुरणे गोपीचन्, एवं चक्क एवं कट्टमञ्चि रामलिङ्गारेड्डि सिआर् रेड्डि इत्युच्यते। एवं काळोजी नारायणराव्, कोमरं भीम्, सय्यद् अहमदुल्ला इति एकः, एवम् अल्लाउद्दीन्, एवञ्च एतादृशाः एते सर्वेपि केचन तस्मिन् समये आसन् इति अस्माकं चरित्रं तावत् वदति। तत्र विशेषरूपेण मया पूर्वमेव उक्तमासीत्, एते सर्वेपि कवयः भवन्ति, एवं विप्लववादिनः भवन्ति, एवं सर्वत्रापि रचनाः अपि कृतवन्तः इति। तेषु विश्वनाथसत्यनारायणः इति एकः प्रसिद्धः भवति, तस्य तावत् अयं विशेषरूपेण कविसम्राट् इति बिरुदभाग् भवति। अस्य सेप्टेम्बर् मासे एव, नाम 1895 मध्ये लब्धजन्मा भवति, अनन्तरं 1976 मध्ये सः दिवङ्गतः इत्यस्ति। अयं विशेषरूपेण सर्वासु शैलीषु, नाम कविताः, एवं नवल्स्, एवं नाटकानि, एवं लघु लघु कथाः, एवं राजकीयशास्त्रं, चरित्रं, तत्त्वशास्त्रं, मतं, सामाजिकशास्त्रं, भाषाशास्त्रं, मनस्तत्त्वशास्त्रम् इत्येवं रूपेण सर्वेषु विषयेषु अयं तावत् लब्धप्रतिष्ठः अस्ति। अस्य तावत् विशेषरूपेण अयं ज्ञानपीठ अवार्ड् अपि प्राप्तवान् अस्ति तेलुगुसाहित्ये, किन्तु अस्य तावत् विशेषरूपेण किमस्ति, संस्कृत काव्यमपि अस्ति तत्र, नाम विषयद्वयं तेन तावत् लिखितमस्ति, नाम साहितीप्रस्थानमिति यद्भवति। वस्तुतस्तु पञ्चविंशत्यधिकाव्यानि अनेन लिखितानि, नाम
काव्य षट्कम् त्रयोदश शतकानि, गेयकाव्यानि पञ्चदश, नाटकानि विशेषरूपेण तत्र लिखितवान् अस्ति। एवं संस्कृतनाटकानि दश संस्कृतनाटकानि अनेन लिखितानि भोः। एवं विमर्शनग्रन्थाः, एवं नाम आन्ध्रभाषायां संस्कृतभाषायां च अयं तत्र बहु लिखितवान् अस्ति। तत्र विशेषरूपेण गिरिशतकमिति एकमस्ति, काळहस्तिशतकं, भद्रगिरिशतकं, कुलस्वामिशतकं, शेषादिशतकं, द्राक्षारामशतकं, नन्दमूरुशतकम् इत्येवं रूपेणापि भवति। एवम् अयं तावत् प्राचीन विधानं यद्भवति तस्मिन् विषये बद्धो भवति। नाम भारतीयसंस्कृतौ एवं संस्कृते च अयम् अत्यन्तं प्रेमी भवति। एवं तेलुगुभाषायां महती प्रतिष्ठा अस्य विद्यते एव। नाम पश्यन्तु, तस्य कवितायां तेलुगुभाषायां भवति कविता, किन्तु संस्कृतमेव भवति। आलनन्नय्यकुलेदु तिक्कनकुलेदा भोगमस्मादृशम् ढलघुस्वादुरसावतारधिषणाहङ्कार संभार दोहल ब्रह्मीमयमूर्तिशिष्युडारैरट्टु दाव्योपपेल चान्द्री मृदुकीर्तिचलपिल्लवंशस्वामिकुन्नट्लुगन् इत्यस्ति भो। अत्र भोगमस्मादृशम् इत्यस्ति। एतत् सर्वं कुतः? तमिळभाषायां वा अन्यस्यां भाषायां वा अस्माभिः तादृशरूपेण प्रयोगः कर्तुं शक्यते वा? नास्ति किल। एवञ्च भोगमस्मादृशम् इति सः संस्कृतं न जानाति चेत् अस्मादृशभोगः इति सामान्यपदमिति वक्तुं शक्यते, अस्मादृशमिति कथं वक्तुं शक्यते? संस्कृतं पठितवान्। अत एव उच्यते आन्द्रियाः बहवः आदौ संस्कृतव्याकरणं पठन्ति, आदौ संस्कृतकाव्यानि पठन्ति, आदौ अमरकोशादिकं पठन्ति, तदनन्तरमेव तेलुगुभाषायां कवितां लिखन्ति। इदं हि निश्चप्रथमस्माभिः वक्तुं शक्य। अस्मादृशम् अलघु, अलघु इत्यनेन गुरु उच्यते, लघु, स्वादु, रस, अवतार, धिषण, अहङ्कार। अरे धिषण इति पदं, धिषणाधीः किल, अतः अहङ्कारस्य सर्वत्र अस्ति इति वक्तुं शक्यते। एवं ब्राह्मीमय इति, एवं व्योम इति पदप्रयोगः, व्योमशब्दः कथं प्रयोक्तुं शक्यते? अतः व्योमगामी इति भवति। एवञ्च एवं कीर्ति, चान्द्री इत्यादिकं सर्वमपि तत्र अस्माभिः वक्तुं शक्यते। एवञ्च एतादृशः आन्ध्रसंस्कृतग्रन्थाः अस्य तावत् बहवः विद्यन्ते। तत्र अमुं तावत् सर्वे तादृशरूपेण तत्र प्रशंसन्ति, यथा तेलुगुभाषायाम् अस्य महती गतिरस्ति, एवं संस्कृतभाषायां च तादृशी एव गतिरस्ति इति वदन्ति। एवं ऋतुसंहारस्य किञ्चित् अनुवादमपि अकरोत् इत्यपि वदन्ति। एवं तत्र बहु तेलुगुसाहित्यमपि अस्ति। एवं संस्कृतनाटका नाम संस्कृतनाटकानि उक्तानि किल भोः, तत्र अमृतशर्मिष्ठम् इति एकं संस्कृतं नाटकमस्ति। एवं गुप्तपाशुपतम् इत्यपि एकं नाटकमस्ति। एतादृशरूपेण अनार्कली इत्यादिरूपेणापि नाटकानि अस्ति तावत् विद्यन्ते। एवं शतकसाहित्यमपि अस्माभिः उक्तमस्ति। एवं अस्य सर्वत्रापि गोदावरी पावनोदारवापूरमखिलभारतम् इत्यस्ति। पावनोदारं पावनम् किमत्र अन्यस्यां भाषायां प्रयोक्तुं शक्यते वा? नास्ति किल। पावन तुङ्गभद्रा समुत्तुङ्गरावः रावमुतोड इति पद्यं किमस्ति? रवः, रावः शब्दः किं? तत् पदं संस्कृतभाषां यः न जानाति सः प्रयोक्तुं शक्नोति वा? नास्ति किल। एवं श्रुति इत्यस्ति,
एवं समुत्पुन्न कैरवदलम कैरवम कुमुदम एवं कृष्णा तरंगम अक्षरज्ञान विमल कृष्णा नदी इत्येवम रूपेण तत्र विद्यते आकृति रामचंद्र विरहाकृति विरहाक रामचंद्र आकृति एवं विरहाकृति प्राकृति हाकृति याकृति राम प्रतिज्ञा अहम सर्व न वदामि भोः बोर्भवति अतः एतादृश रूपेण तत्र एतावत् आंध्र भाषायां कवितां लिखन्ति तेपि संस्कृत भाषाम आश्रित्यैव पद प्रयोगान् कुर्वन्ति इति तदर्थमेव अस्माभिः कानिचन उदाहरणानि अत्र तावत् उक्तानि सन्ति एवं एतादृश रूपेण वान्ध्रीयाः एतावत् संस्कृतज्ञाः एतावत् कवयः एतावत् वीरपुरुषाः एतावत् संस्कृत साहित्य अर्थात् एवं तत्र स्वातन्त्र्य संग्रामे भागम् अगृह्णन् ते सर्वेपि वीरपुरुषाः बहवः आन्ध्रीयाः तत्र चकासति तत्र सन्देहः नास्त्येव एवञ्च एतादृशरूपेण अस्मिन् काले यथाशक्ति यथामति यथासमयम् अयं तावत् अल्पज्ञः तत्र किञ्चिदिव भवतां पुरस्तात् एवं प्रलपितवान् अस्ति अतः अत्र दोषाः भवन्ति क्षन्तव्याः एतादृशम् अवकाशं दत्तवद्भ्यः भवद्भ्यः सर्वेभ्यः अपि अहं धन्यवादं व्याहृत्य विरमामि ओं नमो वेङ्कटेशाय जयतु भारतं जयतु संस्कृतं जयतु अस्माकं आन्ध्र वीरपुरुषाः एवं सर्ववीरपुरुषाश्च नमस्कारो आचार्याः नमो नमः भवतां धन्यवाद समर्पणाय कलाशालां पक्षतः सम्प्रार्थ्यन्ते अस्माकं प्रांशुपालाः आचार्याः वरदगोपालकृष्णन् महाभागाः अहोबिले गारुडशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्या समालिङ्कितवामभागं लक्ष्मीनृसिंहं शरणं प्रपद्ये एतावत्पर्यन्तम् अस्माकं प्रार्थनाम् अङ्गीकृत्य अस्मिन् संस्कृतज्ञ स्वातन्त्र्यवीरपुरुषाणां चरित्राख्यमखे स्ववचांसि एव आहुतीकृत्य एतावत्पर्यन्तम् अस्मान् अनुगृहीतवद्भ्यः चक्रवर्ती रङ्गनाथन् महोदयेभ्यः नमो वाकम् अस्माकं धन्यवादान् समर्पयामः एते महान्ताः भगवतः वेङ्कटेश्वरस्य एवं सर्वतन्त्रस्वतन्त्रस्य कवितार्किकसिंहस्य वेदान्ताचार्यस्य च विशेष अनुग्रहस्य पात्रीभूताः विराजन्ते एतादृशां वचनेन एव एतादृशी तत्र कार्यक्रमः साफल्यमभूत् इति अहं मन्ये तादृशाः महान्तः अत्र आगत्य अस्माकं प्रार्थनाम् अङ्गीकृत्य स्वसंस्कृत वाचा अस्मान् अनुगृहीतवन्तः एतेषां सकाशे किं वयं कर्तुं शक्नुमः पुनः पुनः वयं तत्र एतेषां सविधे अधमन्नाः भवामः एते भगवतः वेङ्कटेश्वरस्य निगमान्तमहादेहस्य अनुग्रहविशेषेण आयुरारोग्य दृढगात्राः भवन्तु इति सम्प्रार्थ्य अस्माकं कलाशालापक्षतः आचार्याणां पक्षतः छात्राणां पक्षतश्च धन्यवादान् समर्पयामः मङ्गलाचरणेन अस्याः सङ्गोष्ठ्याः समापनं कर्तुं लक्ष्मी गुरवः लक्ष्मीन्द्रसिंहाचार्याः सम्प्रार्थ्यन्ते सर्वे भवन्तु सुखिनः भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् नमो नमः एतावता अद्य सभायां समाप्यते श्वः मध्याह्ने वयं पुनः मिलामः नमो नमः